हरिः ओम्। यच्छन्दसां वृषभो विश्वरूपः छन्दोबोध्यमृतां सम्बभूव समेन्द्रो मेधाया शृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विस्रुवं ब्राह्मणकोशासि मेधाया पिहितः श्रुतं मे गोपाय। ॐ शान्तिः शान्तिः शान्तिः। ॐ मेधा देवी जुषमाणा न आगाद्विश्वाचि भद्रा सुमनस्यमाना त्वया जुष्टानुदमाना दुरक्तान् बृहद्वधेम विदधे सुवीराः। त्वया जुष्टऋषिर्भवति देवी त्वया ब्रह्मगतश्रीरुतत्वयाः त्वया जुष्टचित्रं विन्दते वसुसानो जुषस्व ध्रुविणो न मेधे। मेधामा इन्द्रो ददातु मेधां देवी सरस्वती मेधा मे अश्विना उभावा दत्तं पुष्करस्रजा अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः दैवी मेधा सरस्वती सा मा मेधा सुरभिष्टुतागं स्वाहा। आमा मेधा सुरभिस्वरूपा हिरण्यवर्णा जगती जगम्या ऊर्ध्वस्वती पयसा पिन्वमाना सा मा मेधा सुप्रतीका जुषन्तां मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयि इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो ददातु। ॐ हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। ॐ यश्छन्दसां वृषभो विश्वरूपः छन्दोबोध्यमृतां सम्बभूव समेन्द्रो मेधाया शृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विस्रुवं ब्राह्मणकोशासि मेधाया पिहितः श्रुतं मे गोपाय। ॐ शान्तिः शान्तिः शान्तिः।